शिवमानस पूजा स्तोत्रम् रत्नैकल्पिता मानसं हिमजलै स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जाति चम्पका बिल्लपत्रारचितं पुष्पं च धूपां तथा दीपां देवा दयानिधे पशुपते हृत्कल्पितां गृह्यतां सौवर्णे मणिखण्डरत्नरचिते पात्रे धृतां पायसं भक्ष्यां पञ्चविधां पयोदधियुतां रम्भाफलां पायसं शाकानामजुतां जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलां मनसा मया विरचितां भक्त्या प्रभो स्वीकुरु छत्रां चामरयोर्युगां व्याजनाकां चादर्शकां निर्मलां वीणा भेरी मृदङ्गाकाल्कला गीतं च नित्यां तथा साष्टाङ्गां प्रणतिः स्तुतिर्बहुविधा एतां समस्तां मया संकल्पेन समर्पितां तवा विभो पूजां गृहाण प्रभो आत्मा त्वां गिरिजामतिः सहचरा प्राणा शरीरां गृहां पूजाते विषयोपभोगारचना निद्रा समाधिस्थितिः संचार पादयो प्रदक्षिणा विधिः स्तोत्राणि सर्वागीरो यद् यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् इत्येवं हरपूजनं प्रतिदिनं यो वा त्रिसन्ध्यां पठेत् सेवा श्लोका चतुष्टयं प्रतिदिनं पूजा हरेर्मानसि स्वयं सौख्यम् अवाप्नुयादुतिधरं साक्षात् धरेत् दर्शनम् व्यासस्तेन महावसान समये कैलासलोकां गतः कराचरणकृतं वाक्कायजं कर्मजं वा श्रवणानयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत् समस्या जया जया करुणाब्धे श्री महादेवा शम्भो इति शिव मानस पूजा स्तोत्रम्।